श्रीमन्नारायणीयं दशकं 76 गत्वा सान्दीपनिम् अदसदुष्षष्टिमात्रैरहोभिः सर्वज्ञस्त्वं सह मुसलिना सर्वविद्या गृहीत्वा पुत्रं नष्टं यमनिलयनात् आहृतं दक्षिणार्थं दत्वा तस्मै निजपुरमघा नादयन् पाञ्चजन्यम् स्मृत्वा स्मृत्वा पशुपशुदृशः प्रेम भारप्रणुन्नाः कारुण्येन त्वमभिविवशः प्राहिनो रुद्धवं तम् किञ्चामुष्मै परमसुहृदे भक्तवर्याय तासां भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् त्वन्माहात्म्य प्रतिमपिशुनं गोकुलं प्राप्य सायं त्वद्वार्ताभिः बहुसरमयामासनन्दं यशोदां प्रातर्दृष्ट्वा मणिमयरथं शङ्किता पङ्कजाक्ष्यः श्रुत्वा प्राप्तं भवदनुचरं त्यक्तकार्या समीयुषु दृष्ट्वा चैनं त्वदुपमलसत् वेशभूषाभिरामं स्मृत्वा स्मृत्वा तव विलसितान् युच्चकैस्तानि वृद्धालाभा कथमपि पुनः गद्गदां वाचमुचुः सौजन्याधीन् निजपरभिताम् अप्यलं विस्मरन्त्यः श्रीमन् किं त्वं पितृजनकृते प्रेक्षितो निर्दयेन क्वासौ कान्तो नगरसुदृशां हाहरेनातपाय आश्लेषाणाम् अमृतवपुषो हन्तते शुम्भनानाम् उन्मादानां गुहकवचसां विस्मरेत् कान्तका वा रासक्रीडालुलितललितं विश्लतत् केशपाशं मन्दोद्भिन्न श्रमजलकणं लोभनीयं त्वदङ्गं कारुण्याब्दे सकृदभिसमा लिङ्गितुं दर्शयेति प्रेमोन्मादात् भुवनमदन त्वत्प्रियास्त्वां विलेपुः एवं प्रायैर्विवशवचनैर् आकुला गोपिकास्ताः त्वत्सन्देशै प्रकृतिमनयत् सोतविज्ञानगर्भैः भूयस्ताभिर्मुदितमदिभिः त्वन्मयीभिर्वधूभिः तत्तद्वार्ता सरसमनयत् कानिचिद्वासराणि त्वद्ब्रोद्गानैः सहितमनिशं सर्वतो गेहकृत्यं त्वद्वार्तैव प्रसरति मितस्सैव शोत्स्वाभलाभा चेष्टाप्रायस्त्वदनुकृतयस्त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहदधिकं विस्मयादुद्धवोऽयम् राधाया मे प्रियतममिदं मत्प्रियैवं ब्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेव इत्याद्येव प्रवदति सखी त्वत्प्रियो निर्जने माम् इत्थं वादैररमयदयं त्वत्प्रियामुत्पलाक्षी येष्यामित्राग् अनुपगमनं केवलं कार्यभारात् विश्लेषेऽपि स्मरणदृढता सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलति न शिरात् सङ्गमो वा वियोगः तुल्यो वस्यात् अति तव गिरा सोकरो निर्व्यतास्ता एवं भक्ति सकल भुवने नेक्षिता न श्रुता वा
किं शास्त्रौघै किमिह तपसा गोपिकाभ्यो नमोऽस्तु इत्यानन्दाकुलमुपगतं गोकुलदुद्धवं दृष्ट्वा हृष्टो गुरुपुरपते पाहि मामयौगात्। గోపిగా జీవనస్మరణం గోవింద గోవింద. శ్రీ హరయే నమ. శ్రీ పొన్ను గురువాయూరప్పనే శరణం. శ్రీ చోటానికరే భగవతి అమ్మయే శరణం. ఆనంద చిన్మయనే శరణం. నారాయణ అఖిల గురో భగవన్ నమస్తే. సర్వత్ర గోవింద నామ సంకీర్తనం. గోవింద గోవింద.